युत्सु प्रप्रयुत्सु स्विति युदुसु इंद्र आसामासानिन्द्र इंद्र आसान्नेता नेता सानिन्द्र इंद्र आसान्नेता आसान्नेता नेता सामासान्नेता बृहस्पतिर्बृहस्पतिर्नेता सामासान्नेता बृहस्पतिः नेता बृहस्पतिर्बृहस्पतिर्नेता नेता बृहस्पतिर्दक्षिणा दक्षिणा बृहस्पतिर्नेता नेता बृहस्पतिर्दक्षिणा बृहस्पतिर्दक्षिणा दक्षिणा बृहस्पतिर्बृहस्पतिर्दक्षिणा यज्ञो यज्ञो दक्षिणा बृहस्पतिर्बृहस्पतिर्दक्षिणा यज्ञः दक्षिणा यज्ञो यज्ञो दक्षिणा दक्षिणा यज्ञः पुरः पुरो यज्ञो दक्षिणा दक्षिणा यज्ञः पुरः यज्ञः पुरः पुरो यज्ञो यज्ञः पुर एत्वेदु पुरो यज्ञो यज्ञः पुर एतु पुर एत्वेदु पुरः पुर एतु सोमः सोम एतु पुरः पुर एतु सोमः सोमः सोम एत्वेदु सोमः सोम इति सोमः